दशमस्कन्धः अथ चतुःपञ्चाशत्तमोऽध्यायः 54th chapter from sloka 21. इत्युक्त्वा रथमारुह्य सारथिं प्राह सत्वरः श्वान्यत कृष्णः तस्य मे संयुगं भवेत् इत्युक्त्वा रथमारुह्य सारथिं प्राह सत्वरः चोदयाश्वान्यतः कृष्णः तस्य मे संयुगं भवेत्। सद्याहं निशितैर्वाणी गोपालस्य सुदुर्मतेः अद्याहं निशितैर्वाणैर्गोपालस्य सुदुर्मतेः अद्याहं निशितैर्वाणैर्गोपालस्य सुदुर्मतेः वीर्यमदं येन स्वसा मे प्रसभं हृता एष्ये वीर्यमदं येन स्वसा मे प्रसभं हृता नेष्ये वीर्यमदं येन स्वसा मे प्रसभं हृता अद्याहं निशितैर्वाणैर्गोपालस्य सुदुर्मतेः नेष्ये वीर्यमदं येन स्वसा मे प्रसभं हृता कुमतिः ईश्वरस्य प्रमाणवित् कथमानकुमतिः ईश्वरस्य प्रमाणवित् कथमानकुमतिः ईश्वरस्य प्रमाणवित् केन गोविन्दं तिष्ठतिष्ठेत्यदाह्वयत् अथेनैकेन गोविन्दं तिष्ठतिष्ठेत्यथाह्वयत् रथेनैकेन गोविन्दं तिष्ठतिष्ठेत्यथाह्वयत् विकथमानकुमतिः ईश्वरस्य प्रमाणवित् रथेनैकेन गोविन्दं तिष्ठतिष्ठेत्यथाह्वयत् विकृष्य सुदृढं जघ्ने कृष्णं त्रिभिः शरैः धनुर्विकृष्य सुदृढं जघ्ने कृष्णं त्रिभिः शरैः धनुर्विकृष्य सुदृढं जघ्ने कृष्णं त्रिभिः शरैः आहतात्र क्षणं तिष्ठयदूनां कुलपांसनः आहजात्रक्षणं तिष्ठयदूनां कुलपांसनः आहजात्रक्षणं तिष्ठयदूनां कुलपांसनः धनुर्विकृष्य सुदृढं जघ्ने कृष्णं त्रिभिः शरैः आहजात्रक्षणं तिष्ठयदूनां कुलपांसनः प्रयासि स्वसारं मे मुषित्वा द्वंशवद्धविः पुत्रयासि स्वसारं मे मुषित्वा ध्वांसवद्धविः पुत्रयासि स्वसारं मे मुषित्वा ध्वांसवद्धविः हरिष्येद्यमदं मन्दमायिनः कूटयोधिनः हरिष्येद्यमदं मन्दमायिनः कूटयोधिनः हरिष्येद्यमदं मन्दमायिनः कूटयोधिनः कुत्रयासि स्वसारं मे मुषित्वा ध्वांसवद्धविः हरिष्येद्यमदं मन्दमायिनः कूटयोधिनः वन्न मे हतो बाणैशयिता मुञ्जदारिकाम् यावन्न मे हतो बाणैश्चयिथा मुञ्चदारिकाम् यावन्न मे हतो बाणैश्चयिथा मुञ्चदारिकाम् कृष्णोदनुश्चित्वा षड्भिर्विव्याधरुक्मिणम् धनुश्चित्वा
पञ्चदारिकाम् स्वयं कृष्णो धनुश्चित्वा षड्भिर्विव्याधरुक्मिणम् हस्तभिः चतुरो वाहनं द्वाभ्यां सूतं ध्वजं त्रिभिः अष्टभिः चतुरो वाहान् द्वाभ्यां सूतं ध्वजं त्रिभिः अष्टभिः चतुरो वाहान् द्वाभ्यां सूतं ध्वजं त्रिभिः तथान्यद्धनुरादाय कृष्णं विव्याध पञ्चभिः तथान्यद्धनुरादाय कृष्णं विव्याध पञ्चभिः तथान्यद्धनुरादाय कृष्णं विव्याध पञ्चभिः अष्टभिः चतुरो वाहान् द्वाभ्यां सूतं ध्वजं त्रिभिः तथान्यद्धनुरादाय कृष्णं विव्याध पञ्चभिः सन्ताडितष्टरोघैस्तु चिच्छेदधनुरच्युतः तैस्ताडितशरौघैस्तुचिच्छेदधनुरच्युतः तैस्ताडितशरौघैस्तुचिच्छेदधनुरच्युतः पुनरन्यदुपादत्त तदपि अच्छिनदव्ययः पुनरन्यदुपादत्त तदपि अच्छिनदव्ययः पुनरन्यदुपादत्त तदपि अच्छिनदव्ययः तैस्ताडितशरौघैस्तुचिच्छेदधनुरच्युतः पुनरन्यदुपादत्त तदपि अच्छिनदव्ययः दीर्घं पट्टिशं शूलं चर्मास्मि शक्तितोमरौ परिघं पट्टिशं शूलं चर्मासि शक्तितोमरो परिघं पट्टिशं शूलं चर्मासि शक्तितोमरो यद्यद् आयुधमादत्त तत्सर्वं सोच्छिनद्धरिः यद्यदायुधमादत्त तत्सर्वं सोच्छिनद्धरिः यद्यदायुधमादत्त तत्सर्वं सोच्छिनद्धरिः परिघं पट्टिशं शूलं चर्मासि शक्तितोमरो यद्यदायुधमादत्त तत्सर्वं सोच्छिनद्धरिः तपोरतादवप्लुत्य खड्गपाणिर्जिघांसया रथावप्लुत्य खड्गपाणिर्जिघांसया रथावप्लुत्य खड्गपाणिर्जिघांसया अभ्यद्रवत्क्रुद्धः पतङ्गैव पावकम् कृष्णमभ्यद्रवत्क्रुद्धः पतङ्ग इव पावकम् कृष्णमभ्यद्रवत्क्रुद्धः पतङ्ग इव पावकम् ततो रथादवप्लुत्य खड्गपाणिर्जिघांसया कृष्णमभ्यद्रवत्क्रुद्धः पतङ्ग इव पावकम् तस्य चापततः खड्गं तिलशश्चर्मचेषुभिः अस्य चापततः खड्गं तिलशश्चर्मचेषुभिः तस्य चापततः खड्गं तिलशश्चर्मचेषुभिः मादते दिग्भं वृप्पिणं हन्तुमुद्यतः चित्वासि मातरे दिग्मं रुक्मिणं हन्तुमुद्यतः चित्वासि मातरे दिग्मं रुक्मिणं हन्तुमुद्यतः तस्य चापततः खड्गं तिलशश्चर्मचेषुभिः चित्वासि मातरे दिग्मं रुक्मिणं हन्तुमुद्यतः दृष्ट्वा भ्रातृवधो योगं रुक्मिणी भयविह्वला दृष्ट्वा भ्रातृवधोद्योगं रुक्मिणी भयविह्वला दृष्ट्वा भ्रातृवधोद्योगं रुक्मिणी भयविह्वला पतित्वा पादयोर्भर्तुः उवाच करुणं सती पतित्वा पादयोर्भर्तुः उवाच करुणं सती पतित्वा पादयोर्भर्तुः उवाच करुणं सती दृष्ट्वा भ्रातृवधोद्योगं रुक्मिणी भयविह्वला पतित्वा पादयोर्भर्तुः उवाच करुणं सती
योगेश्वरा प्रमेयात्मन्देव जगत्पते योगेश्वरा प्रमेयात्मन्देव देव जगत्पते योगेश्वरा प्रमेयात्मन्देव देव जगत्पते नार्यसि कल्याण भ्रातरं मे महाभुज अन्तं नारसि कल्याणं भ्रातरं मे महाभुजा अन्तं नारसि कल्याणं भ्रातरं मे महाभुजा योगेश्वरा प्रमेयात्मन्देव देव जगत्पते अन्तं नारसि कल्याणं भ्रातरं मे महाभुजा उवाच श्रीशुक उवाच परित्रास विकम्पिताङ्गया तया परित्रास विकम्पिताङ्गया तया परित्रास विकम्पिताङ्गया शुष्यन्मुखरुद्धकण्ठया शुचावशिष्यन्मुखरुद्धकण्ठया शुचावशिष्यन्मुखरुद्धकण्ठया विश्रंसित हेममालया कादर्य विश्रंसित हेममालया कादर्य विश्रंसित हेममालया पादः करुणोऽन्यवर्तत गृहीतपादः करणान्यवर्तत गृहीतपादः करणान्यवर्तत श्रीशुक उवाच तया परित्रास विकम्पिताङ्गया शुचावशिष्यन्मुखरुद्धकण्ठया कादर्य विश्रंसित हेममालया गृहीतपादः करणान्यवर्तत शैलेन बद्ध्वा तमसाधुकारिणम् शैलेन बद्ध्वा तमसाधुकारिणम् शैलेन बद्ध्वा तमसाधुकारिणम् श्रुकेशं प्रवपन्वरूपयत् श्मश्रुकेशं प्रवपन्यरूपयत् श्मश्रुकेशं प्रवपन्यरूपयत् मावन्नमर्दुः परसैन्यमद्भुतम् तावन्ममर्दो परसैन्यमद्भुतम् तावन्ममर्दो परसैन्यमद्भुतम् प्रवीरानलिनीं यथा गजाः प्रवीरानलिनीं यथा गजाः प्रवीरानलिनीं यथा गजाः शैलेन बद्ध्वा तमसाधुकारिणम् श्मश्रुकेशं प्रवपन्यरूपयत् तावन्ममर्दुः परसैन्यमद्भुतम् यदुप्रवीरानलिनीं यथा गजाः कृष्णान्तिकमुपव्रज्य ददृशुः सप्तऋषिणम् कृष्णान्तिकमुपव्रज्य ददृशुः तत्ररुक्मिणम् कृष्णान्तिकमुपव्रज्य ददृशुः तत्ररुक्मिणम् भूतं हतप्रायं दृष्ट्वा सङ्कर्षणो विभुः तथा भूतं हतप्रायं दृष्ट्वा सङ्कर्षणो विभुः तथा भूतं हतप्रायं दृष्ट्वा सङ्कर्षणो विभुः करुणो भगवान् कृष्णमब्रवीत् विमुच्यबद्धं करुणो भगवान् कृष्णमब्रवीत् विमुच्यबद्धं करुणो भगवान् कृष्णमब्रवीत् कृष्णान्तिकमुपव्रज्य ददृशो तत्र रुक्मिणम् तथा भूतं हतप्रायं दृष्ट्वा सङ्कर्षणो विदुः विमुच्यबद्धं करुणो भगवान् कृष्णमब्रवीत् यथाभिदं त्वया कृष्ण कृतमस्मज्जुगुप्सितम् असाध्विदं त्वया कृष्णकृतमस्मज्जुगुप्सितम् असाध्विदं त्वया कृष्णकृतमस्मज्जुगुप्सितम् श्वश्रुकेशानां वैरूप्यं सुहृदो वदः अपनं श्मश्रुकेशानां वैरोप्यं सुहृदो वदः
श्मश्रुकेशानां वैरोग्यं सुहृदोऽवधः असाध्विदं त्वया कृष्णकृतमस्मज्जुगुप्सितम् वदनं श्मश्रुकेशानां वैरोग्यं सुहृदोऽवधः स्वान् साध्य सूयेथा भ्रातुर्वैरूप्यचिन्तया मैवास्मान् साध्यसूयेथा भ्रातुर्वैरोप्यचिन्तया मैवास्मान् साध्यसूयेथा भ्रातुर्वैरोप्यचिन्तया सुखदुःखदो न चान्योऽस्ति यतस्वकृतभुक् पुमान् सुखदुःखदो न चान्योऽस्ति यतस्वकृतभुक्पुमान् सुखदुःखदो न चान्योऽस्ति यतस्वकृतभुक्पुमान् मैवास्मान् साध्यसूयेथा भ्रातुर्वैरोप्यचिन्तया सुखदुःखदो न चान्योऽस्ति यतस्वकृतभुक्पुमान् बन्धुः वदार्हदोषोऽपि न बन्धोर्वदमर्हति त्याज्यत्वेनैव दोषेण हतः किं हन्यते पुनः त्याज्यत्वेनैव दोषेण हतः हन्यते पुनः त्याज्यत्वेनैव दोषेण हतः हन्यते पुनः बन्धोऽवधार्हदोषोऽपि न बन्धोर्वधमर्हति त्याज्यत्वेनैव दोषेण हतः हन्यते पुनः क्षत्रियाणामयं जन्मः प्रजापति विनिर्मितः क्षत्रियाणामयं धर्मः प्रजापतिविनिर्मितः क्षत्रियाणामयं धर्मः प्रजापतिविनिर्मितः भ्रातापि भ्रातरं हन्याद्येन घोरस्तरस्ततः भ्राताभिभ्रातरं हन्याद्येन घोरस्तरस्ततः भ्राताभिभ्रातरं हन्याद्येन घोरस्तरस्ततः क्षत्रियाणामयं धर्मः प्रजापतिविनिर्मितः भ्राताभिभ्रातरं हन्याद्येन घोरतरस्ततः नमः हरे नमः